श्रीगुरुभ्यो नमः। हरिः ओं। श्रीगणेशाय नमः। श्रीमात्रे नमः। ओम एकानेकाक्षराकृत्यै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दम् 5 अध्यायम् 6 महिषन् ओं नमश्चण्डिकायै व्यासोवाच ताम्रेत मूर्छिते दैत्ये महिषक्रोधसंयुतः समुद्यम्य गतां कुर्वीं देवानुभजगाकामः तिष्ठन्त्वत्यसुरा सर्वे हन्म्यहं गतया किल सर्वे बलिभुजकामं बलहीना सदैव हि इत्युक्त्वा सौ गजारूढं सम्प्राप्य मदगर्भितः जगान गतया तूर्णं बाहुमूले महाभुजः सोऽपि वज्रेण घोरेण चिच्चेताशु कथां च तां प्रहर्तुकामत्वरितो जगाम महिषं प्रति। हयारीरपि कोपेन खड्गमादाय सुप्रभं ययाविन्द्रमहावीर्यं प्रहरिष्य निवान्तिकं बभूव च तयोर्युद्धं सर्वलोकभयावहमायुधै विविधै तत्र मुनिविस्मयकारकं चकाराशु तदा दैत्यो मायां मोहकरीं किल शाम्बरीं सर्वलोकग्निं मुनीनामपि मोहिनीं कोटिशो महिषा तत्र तत्रूपा तत्पराक्रमाः तदृशा सायुधा सर्वे निघ्नन्तो देववाहिनीं मघवा विस्मितस्तत्र दृष्ट्वा तां दैत्यनिर्मितां बभूवाति भयोद्विग्नो मायां मोहकरीं किल वरुणोऽपि सुसन्द्रस्तथैव धननायकः यमो पलायन परा सर्वे बभूवुर्मोहितासुराः ब्रह्मविष्णुमहेशानां स्मरणं शत्रुरुद्यताः तत्र जग्मुक्षकाजेशाः स्मृतमात्रासुरोत्तमाः हंसतार्क्ष्यवशारूढाः त्रातुकामावरायुधाः शौरिस्तां मोहिनीं दृष्ट्वा सुदर्शनमदोज्ज्वलं मुमोच तद्तेजसैव माया सा विलयं गता वीक्षतान् महिषस्तत्र सृष्टिस्थित्यन्तकारिणः योद्धुकामसमादाय परिगं समुपाद्रवत् महिषाख्यो महावीरः सेनानी चिक्षुरस्तथा उग्रास्यश्चोग्रवीर्यश्च तद्रुवुर्युद्धकामुकाः सन्नद्धा धृतचापास्ते रथारूढा मदोत्तदा परिववृसुरान् सर्वान् वृकायिव सुवत्सकान् बाणवृष्टिं ततश्चक्रुः दानवा मतगर्भिताः सुरा चापि तथा चक्रुः परस्परजिगांसवः अन्तको हरिमासाद्य पञ्चबाणीन् शिलाशितान् मुमोच विषसन्दिग्धान् कर्णाकृष्टान् महाबलान् वासुदेवोऽप्यसम्प्राप्तान् विशिकानाशुकैस्तदा चिच्छेद तान् पुनः पञ्चमुमोच रिपुनाशनः तयोः परस्परं युद्धं बभूव हरिदैत्ययोः बाणासि चक्रमुसलैः गदाशक्तिपर्वतैः महेशां तद्गयोर्युद्धं तुमुलं लोम इन्द्रबाष्कलयोस्तद्वन्महिषासुररुद्रयोः यमत्रिनेत्रयोः तद्वन् महाहनुदनेशयोः असिलोमवर्णयोः युद्धं परमदारुणं गरुडं गदया दैत्यो जगान हरिवाहनं स तापातकेनाङ्गो निःश्वसन्नवतिष्ठत शौरिस्तं दक्षिणेनाशु हस्तेन परिसान्त्वयन् स्थिरं चकार देवेशो वैनतेयं महाबलं समाकृष्य धनुषार्गं मुमोच विशिकान् बहून् अन्तको परिकोपेन हन्तुकामो जनार्दनः दानवोऽपि क्षप्तान् बाणां छिच्छेद स्वशरैषितैः पञ्चाशद्भिः हरिं कोपात् जगान च शिला चक्रं मुमोच वेगेन सहस्रारं सुदर्शनं त्यक्तं सुदर्शनं दूरात् स्वचक्रेण निवारयत् नानाद च महाराज देवान् सम्मोहयन्निव दृष्ट्वा तु विफलं जातं चक्रं देवस्य शार्ङ्गिणः जग्मुशोकं सुरा सर्वे दानवास्तदा वासुदेवोऽपि तरसा दृष्ट्वा देवांशुकावृतान् गतां कौमोदकीं धृत्वा दानवसमुपाद्रवत् तं जगाना
चातिवेगेन मूर्ध्निमायाविनं हरिः स गताभिहतो भूमौ निपपातातिमूर्छितः तं तथा पतितं वीक्ष्य हयारिरतिकोपनः आजगामरमानाथं त्रासयन्नति चापस्यानिनदं चोग्रं चकार नन्दयन् सुरान् शरवृष्टिं चकाराशु भगवान् महिषोपरि सोऽपि चिच्छेदबाणौगैः ताञ्चरान् गगनेरितान् तयोर्युद्धमभूद्राजन् परस्परभयावहं कथया ताडयामास केशवो मस्तकोपरि सगतभिहतो मूर्ध्नि पपातोर्व्यां सुमूर्छितः हाहाकारो महानासीत् सैन्ये तस्य सुदारुणः स विहाय व्यतां दैत्यो मुहूर्तादुत्थितः पुनः गृहीत्वा परिगम्शीर्षे जगान मधुसूदनं परिगेणाहतस्तेन मूर्छामापजनार्दनः मूर्छितं तमुवाहाशु जगाम गरुडोरणात् परावृत्ते भयं प्रापुस्स दुःखार्ताः चुक्रुशुश्चरणाजिरे ग्रन्थमानान् सुरान् वीक्ष्य शङ्करशूलभृत्तदा महिषं तरसाप्येद्य प्राहरद्रोषसंयुतः सोऽपि शक्तिं मुमोचात शङ्करस्योरसि स्फुटं जगर्जस च दुष्टात्मा वञ्चयित्वा त्रिशूलकं शङ्करोऽपि तदा पीडां न प्रापोरसि ताडितः तं जगान त्रिशूलेन कोपदरुणलोचनः संलग्नं शङ्करं दृष्ट्वा महिषेण दुरात्मना आजगाम हरिस्तावत् त्यक्त्वा मूर्छां प्रहारजां महिषस्तु तदा वीक्ष्य सम्प्राप्तौ हरिशङ्करौ युद्धकामौ महावीर्यो चक्रशूलधरौ जगाम सम्मुखस्तावत् सङ्ग्रामार्थं महाभुजः माहिषं वपुरास्ताय तुन्वन् पुच्छं समुद्घटं चकार भैरवं नादं त्रासयन्नामरानपि तुन्वन् शृङ्गे महाकायो दारुणो जलदो यथा शृङ्गाभ्यां पर्वतां शृङ्गां शिक्षेप पृशमुद्घटान् दृष्ट्वा तौ तु महावीर्यो दानवं देवसत्तमौ चक्रतुर्बाणवृष्टिं च दानवोपरि दारुणं कुर्वाणौ बाणवृष्टिं तौ दृष्ट्वा हरिहरौ हरिः शिक्षेप गिरिशृङ्गं तु पुच्छेनावृत्य दारुणम् आपद दन्तं गिरिं वीक्ष्य भगवान् सात्वतां पतिः विशिखैः शतदा चक्रे चक्रेणाशु जगानतं हरिचक्र उत्तस्थौ च क्षणान् नूनं मानुषं वपुरास्थितः गदापाणिर्महाघोरो दानवपर्वतोपमः मेघनादं ननादोचैः भीषयन्नमरानपि तच्छ्रुत्वा भगवान् विष्णुः पाञ्चजन्यं समुज्ज्वलं पूरयामास तरसा शब्दं कर्तुं करस्वरं तेन शब्देन शङ्कस्य भयत्रस्ताश्च दानवाः बभूवुर्मुदिता देवा ऋषयश्च तपोधनाः इति श्रीमद्देवी भागवतमहापुराणे अष्टादशसाहस्र्यां संहितायां पञ्चमस्कन्धे महिषासुरसेन्द्रादिदेवैः सह युद्धवर्णनं नाम षष्ठोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।